सवेन्थ श्लोका न शास्ता न शास्ता न न शास्त्रम न शिष्यो न शिष्यो न शिक्षा न शिक्षा न चत्वम न चत्वम न न चायम प्रपंचह प्रपंचा हा स्वरूपाव बोधो स्वरूपाव बोधो विकल्पास हिश्नु हो तदेको वशिष्टस शिवा केवलो हम तदेको वशिष्टस शिवा केवलो हम न शास्ता न शास्त्रं न शिष्यो नक्षा न शास्ता न शास्त्रं न शिष्यो न शिक्षा न चत्वं न चाहं न चायं प्रपञ्चः न च त्वं न चाहं न चायं प्रपञ्चः स्वरूपावबोधो विकल्प स्वरूपावबोधो विकल्पा सहिष्णुः तदेको वशिष्ट शिवः केवलोहम् तदेको वसिष्ठ शिवः केवलोहम् श्लोकः न शास्ता न शास्त्रं न शिष्यो न शिक्षा न च त्वं न चाहं न चायं प्रपञ्चः स्वरूपावबोधो विकल्पासहिष्णुः तदेको वसिष्ठिवः केवलोऽहं तदेको वसिष्ठिवः केवलोऽहम्